नमस्ते स्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोस्तु ते नमस्ते गरुडारूढे डोलासुरभयङ्करि सर्वपापहरे देवी महालक्ष्मी नमोस्तु ते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करि सर्वदुःख हरे देवि महालक्ष्मि नमोस्तु ते सिद्धिबुद्धिप्रदे देवि भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ति सदा देवि महालक्ष्मि नमोस्तु ते आद्यन्तरहिते देवि आदिशक्ति महेश्वरी योगज्ञे योगसम्भूते महालक्ष्मी नमोस्तु ते स्थूलसूक्ष्ममहारौद्रे महालक्ष्मी महोदरे सर्वपापहरे देवि महालक्ष्मि नमोस्तु ते पद्मासनस्तिते देवि परब्रह्मस्वरूपिणि परमेशि जगन्माता महालक्ष्मी नमोस्तु ते श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगत्तिते जगन्माता महालक्ष्मी नमोऽस्तु ते महालक्ष्मैष्टकम् स्तोत्रम् यः पठेद् भक्तिमान्नरः सर्वसिद्धिमवाप्नोति राज्ञम् प्राप्नोति सर्वदा एककाले पठे नित्यम् महापापविनाशनम्